अथ षष्ठोऽध्यायः। अगस्त्य उवाच तस्मात् संगमतो विप्र पश्चिमे दिक्तटे स्थितं सीताकुण्डमिति ख्यातं सर्वकामफलप्रदं यत्र स्नात्वा नरो विप्र सर्वपापैः प्रमुच्यते सीतया किल तत्कुण्डं स्वयमेव विनिर्मितं रामेण वरदानाच्च महाफलनिधीकृतं। श्रीराम उवाच शृणु सीते प्रवक्ष्यामि माहात्म्यं भुवि यादृशं त्वत्कुण्डस्यास्य सुभगे त्वत्प्रीत्या कथयाम्यहम्। अत्र स्नानं च दानं च जपो होमस्तपोऽथवा सर्वमक्षयतां याति विधानेन शुचिस्मिते। मार्गकृष्णचतुर्दश्यां तत्र स्नानं विशेषतः सर्वपापहरं देवी सर्वदा स्नायिनां नृणाम्। इति रामो वरं प्रादात् सीतायै च प्रजाप्रियः तदा प्रभृति सर्वत्र तत्तीर्थं भुवि वर्तते सीताकुण्डमिति ख्यातं जनानां परमाद्भुतम्। तस्मिंस्तीर्थे नरः स्नात्वा नूनं राममवाप्नुयात्। तत्र स्नानेन दानेन तपसा च विशेषतः गन्धैर्माल्यैर्धूपदीपैः नानाविभवविस्तरैः रामं सम्पूज्य सीतां च मुक्तः स्यान्नात्र संशयः। मार्गे मासि च स्नातव्यं गर्भवासो न जायते अन्यदापि नरः स्नात्वा विष्णुलोकं स गच्छति। विभोर्विष्णुहरेर्विप्र रम्ये पश्चिमदिक्तटे देवश्चक्रहरिर्नाम सर्वाभीष्टफलप्रदः। तस्य चक्रहरेर्विप्र महिमा नहि मानवैः शक्यो वर्णयितुं धीरैरपि बुद्धिमतां वरैः। ततः पश्चिमदिग्भागे नाम्ना पुण्यं हरिस्मृति विष्णोरायतनं ख्यातं परमार्थफलप्रदं। यस्य दर्शनमात्रेण सर्वपापैः प्रमुच्यते तयोर्दर्शनतो यान्ति तेषां पापानि देहिनां। तानि पापानि यावन्ति कुर्वते भुवि ये नराः। पुरा देवासुरे जाते संग्रामे भृशदारुणे दैत्यैर्वरमधोत्सिक्तैः देवायुधि पराजिताः। तेषां पलायमानानां देवानामग्रणीर्हरः संस्थम्भ्य चैव तान् सर्वान् पुरस्कृत्याम्बुजासनम्। क्षीरोदशायिनं विष्णुं शेषपर्यङ्कशायिनं लक्ष्म्योपविष्टपार्श्वे च चरणाम्बुजहस्तया। नारदाद्यैर्मुनिवरैः उद्गीतगुणगौरवं गरुडेन पुरस्थेन अनिशम् अञ्जलिना स्तुतम्। क्षीराब्धिजलकल्लोलमदबिन्द्वङ्किताम्बरं तारकोत्कर विस्फार तारहार विराजितं। पीताम्बरमतिस्मेर विकाशद्भावभावितं बिभ्रतं कुण्डलं स्थूलं कर्णाभ्यां मौक्तिकोज्ज्वलं रत्नवल्लीमिव स्वच्छां श्वेतद्वीपनिवासिनीं किरीटं पद्मरागानां वलयं दधतं परं मित्रस्य राहुवित्रासनिवर्तनमिवापरं सकौस्तुभ
प्रभाचक्रं बिभ्राणं प्रवलारुणम् परां चतुर्मुखोत्पत्तिकल्पसङ्कल्पनामिव शरणं स जगामाशु विनीतात्मा स्तुवन्निति। तस्मिन्नवसरे शम्भुः सर्वदेवगणैः सह तुष्टाव प्रयतो भूत्वा विष्णुं जिष्णुं सुरद्विषाम्। ईश्वर उवाच संसारार्णवसंतार सुपर्णसुखदायिने मोहतीव्रतमोहारि चन्द्राय हरये नमः। स्फुरत्संविन्मणिशिखां चित्तसङ्गतिचन्द्रिकां प्रपद्ये भगवद्भक्तिमानसोद्यानवाहिनीम्। हेलोल्लासत्समुत्साहशक्तिं व्याप्तजगत्त्रयां या पूर्वकोटिर्भावानां सत्त्वानां वैष्णवीति वा। पवनान्दोलिताम्भोजदलपर्वान्तवर्तिनां पततामिव जन्तूनां स्थैर्यमेका हरिस्मृतिः। नमः सूर्यात्मने तुभ्यं संवित्किरणमालिने हृत्कुशेशयकोशश्री समुन्मेषविधायिने। नमस्तस्मै यमवते योगिनां गतये सदा परमेशाय वै पारे महसां तमसां तथा यज्ञाय भुक्तहविषे ऋग्यजुस्सामरूपिणे। नमः सरस्वती गीतदिव्यसद्गुणशालिने शान्ताय धर्मनिधये क्षेत्रज्ञायामृतात्मने शिष्ययोगप्रतिष्ठाय नमो जीवैकहेतवे घोराय मायाविधये सहस्रशिरसे नमः। योगनिद्रात्मने नाभिपद्मोद्भूतजगत्सृजे नमः सलिलरूपाय कारणाय जगत्स्थितेः कार्यमेयाय बलिने जीवाय परमात्मने गोप्त्रे प्राणाय भूतानां नमो विश्वाय वेधसे दृप्ताय सिंहवपुषे दैत्यसंहारकारिणे वीर्यायानन्तमनसे जगद्भावभृते नमः। संसारकारणज्ञानमहासन्तमसच्छिदे अचिन्त्यधाम्ने गुह्याय रुद्रायात्युद्विजे नमः। शान्ताय शान्तकल्लोलकैवल्यपददायिने सर्वभावातिरिक्ताय नमः सर्वमयात्मने। इन्दीवरदलश्यामं स्फूर्झत्किञ्जल्कविभ्रमं बिभ्राणं कौस्तुभं विष्णुं नौमि नेत्ररसायनम्। अगस्त्य उवाच इति स्तुतः प्रसन्नात्मा वरदो गरुडध्वजः ववर्ष दृष्टिसुदया सर्वान् देवान् कृपान्वितः। उवाच मधुरं वाक्यं प्रश्रयावनतान् सुरान्। श्रीभगवानुवाच जानामि विबुधाः सर्वमभिप्रायं समाधितः दैतेयैर्विक्रमाक्रान्तं पदं समरदर्पितैः। सबलैः बलहीनानां प्रतापो विजितः परैः। साम्प्रतं तु विधास्यामि तपो युष्मद्बलाय वै। अयोध्यानगरे गत्वा करिष्ये तप उत्तमं गुप्तो भूत्वा भवत्तेजो विवृद्ध्यै
दैत्यशान्तये भवन्तोऽपि तपस्तीव्रं कुर्वन्त्वमलमानसाः अयोध्यां प्राप्यतां देवा दैत्यनाशाय सत्वरम्। अगस्त्य उवाच इत्युक्त्वान्तर्ददे देवान् देवो गरुडवाहनः अयोध्यामागतः क्षिप्रं चकार तप उत्तमम्। गुप्तो भूत्वा यथा विद्वन् सुरतेजोभिवृद्धये तेन गुप्तहरिर्नाम देवो विख्यातिमागतः। आगतस्य हरेः पूर्वं यत्र हस्ततलाच्युतं सुदर्शनाख्यं तच्चक्रं तेन चक्रहरिस्मृतः। तयोर्दर्शनमात्रेण सर्वपापैः प्रमुच्यते हरेस्तेन प्रभावेन देवाः प्रबलतेजसः जित्वा दैत्यान् रणे सर्वान् सम्प्राप्य स्वपदान्यथ रेजिरे विपुलानन्दैः असुरान् आर्दयन्स्ततः। ततः सर्वे समेत्याशु बृहस्पतिपुरःसराः देवाः सर्वे नमन् मौलिमालार्चितपदाम्बुजम् हरिं द्रष्टुमथागच्छन्नयोध्यायां समुत्सुकाः आगत्य च ततः श्रुत्वा नानाविधगुणाधरम् भावैः पुण्यैः समभ्यर्च्य नत्वा प्राञ्जलयस्तदा हरिमेकाग्रमनसा ध्यायन्तो ध्याननिष्ठिताः तानागतान् समालोक्य पदभक्त्या कृतानतीन् प्रसन्नः प्राह विश्वात्मा पीतवासा जनार्दनः। श्रीभगवानुवाच भो भो देवा भवन्तश्च चिराद्दिष्ट्याद्य संगताः अधुना भवतामिच्छां कां करोमि सुरा अहम् तद्ब्रूतत्वरिता मह्यं किं विलम्बेन निर्भयाः। देवावूचुः भगवन् देवदेवेश त्वया सम्प्रति सर्वशः सर्वं समभवत्कार्यं निष्पन्नं वै जगत्पते तथापि सर्वदा भाव्यं नित्यं देव त्वया विभो अस्मद्रक्षार्थमत्रैव विजितेन्द्रियवर्त्मना एवमेव सदा कार्यं शत्रुपक्षविनाशनं। श्रीभगवानुवाच एवमेतत् करिष्यामि भवतामरिसञ्जयं श्रीमतां तेजसो वृद्धिं करिष्यामि सदासुराः कथेयं च सदाख्यातिं लोके यास्यति चोत्तमाम्। अयं नाम्ना गुप्तहरिः देवो भुवनविश्रुतः मदीयं परमं गुह्यं स्थानं ख्यातिं समेष्यति। अत्र यः प्राणिनां श्रेष्ठः पूजायज्ञजपादिकं करोति परया भक्त्या स याति परमां गतिम्। अत्र यः कुरुते दानं यथाशक्त्या जितेन्द्रियः स स्वर्गमतुलं प्राप्य न शोचति कदाचन। अत्र मत्प्रीतये देवाः प्राणिभिर्धर्मकाङ्क्षिभिः दातव्या गौः प्रयत्नेन सवत्सा विधिपूर्वकम्। स्वर्णशृङ्गीरौप्यकुरी वस्त्रद्वय समावृता कांस्योपदोहना ताम्रपृष्ठी बहुगुणान्विता रत्नपुच्छा दुग्धवती घण्टाभरणभूषिता अर्चिता गन्धपुष्पाद्यैः सुप्रसन्नामृतप्रजा विजाय वेदविज्ञाय गुणिने निर्मलात्मने विष्णुभक्ताय विदुषे आनृशंस्यरताय च ब्राह्मणाय च गौर्देया
सर्वत्र सुखमश्नुते न देयाद्विजमात्राय दातारं सोवपातयेत् मत्प्रीतयेत्र दातव्या निर्मलेनान्तरात्मना स्नातं यैश्च विशुद्ध्यर्थम् अत्र मद्भक्तितत्परैः तेषां स्वर्गतयो नित्यं मुक्तिः करतले स्थिता तथा चक्रहरेः पीठे मत्प्रीत्यै दानमुत्तमं जपहोमादिकं चापि कर्तव्यं यत्नतो नरैः भवन्तोऽपि विधानेन यात्रां कुर्वन्तु सत्तमाः अस्माद् गुप्तहरे स्थानान् निकटे संगमे शुभे प्रत्यग्भागे गोप्रताराद्योजनत्रय सम्मिते गर्घराम्बुतरङ्गिण्या सरयूः सङ्गता यतः अत्र स्नात्वा विधानेन द्रष्टव्योऽत्र प्रयत्नतः देवो गुप्तहरिर्नाम सर्वकामार्थसिद्धिदः अगस्त्य उवाच इत्युक्त्वान्तर्दधे देवः पीताम्बरधरोच्युतः देवापि विधानेन कृत्वा यात्रां प्रयत्नतः अयोध्यायां स्थिता नित्यं हरेर्गुणविमोहिताः तदा प्रभृति विप्रेन्द्र तत्स्थानं भुवि पप्रथे कार्तिक्यां तु विशेषेण यात्रा संवत्सरी भवेत् विभोर्गुप्तहरेरत्र संगमस्नानपूर्विका गोप्रतारे च तीर्थेऽस्मिन् सरयूगर्घराश्रिते स्नात्वा देवोऽर्चनीयोऽयं सर्वकामफलप्रदः तथा चक्रहरेर्यात्रा कर्तव्या सुप्रयत्नतः मार्गशीर्षस्य विशदे पक्षे हरितिथौ नरैः एवं यः कुरुते यात्रां विष्णुलोके स मोदते श्रीसूत उवाच एवमुक्त्वा तु विरते मुनौ कलशजन्मनि कृष्णद्वैपायनो व्यासः पुनराह सविस्मयः व्यास उवाच अत्याश्चर्यमयीं ब्रह्मन् कथामेतां तपोधनः उक्तवानसि येनैतत् साश्चर्यं मम मानसं विस्तरेण मम ब्रूहि माहात्म्यं परमाद्भुतं शृणु संगममाहात्म्यं विप्रेन्द्र परमाद्भुतं स्कन्ददेवाच्छ्रुतं सम्यक् कथयामि तथा तव दशकोटिसहस्राणि दशकोटिशतानि च तीर्थानि सरयूनद्या गर्घरोदकसङ्गमे निवसन्ति सदा विप्र स्कन्दादवगतं मया देवतानां सुराणां च सिद्धानां योगिनां तथा ब्रह्म विष्णु शिवानां च सान्निध्यं सर्वदा स्थितं तस्मिन् संगमसलिले नरस्नात्वा समाहितः संतर्प्य पितृदेवांश्च दत्त्वा दानं स्वशक्तितः हुत्वा वैष्णवमन्त्रेण शुचिर्यत्फलमाप्नुयात् तदिहैकमना विप्र शृणु यत् कथयामि ते अश्वमेध सहस्रस्य वाजपेयशतस्य च कुरुक्षेत्रे महाक्षेत्रे राहुग्रस्ते दिवाकरे सुवर्णदाने यत् पुण्यम् अहन्यहनि तद्भवेत् अमावास्यां पौर्णमास्यां द्वादश्योरुभयोरपि अयने च व्यतीपाते स्नानं वैष्णवलोकदं तिष्ठेद्युगसहस्रं तु पादेनैकेन यः पुमान् विधिवत् संगमे स्नायात् पौष्यां तत् अविशेषतः लम्बते अवाक्षिरायस्तु युगानाम् अयुतं पुमान् स्नातानां शुचिभिस्तोयैः संगमे प्रयतात्मनां व्युष्टिर्भवति या पुंसां न सा क्रतुशतैरपि पौषे मासि विशेषेण स्नानं बहुफलप्रदं
पौषे मासि विशेषेण यः कुर्यात् स्नानमादृतः ब्राह्मणक्षत्रियो वैश्यः शूद्रो वा वर्णसंकरः स याति ब्रह्मणस्थानं पुनरावृत्तिवर्जितं पौषे मासि तु यो दद्यात् घृताढ्यं दीपमुत्तमम् विधिवत् श्रद्धया विप्र शृणु तस्यापि यत्फलम् नानाजन्मार्जितं पापं स्वल्पं बह्वपि वा भवेत् तत्सर्वं नश्यति क्षिप्रं तोयस्थं लवणं यथा आयुरारोग्यमैश्वर्यं सन्तति सौख्यमुत्तमं प्राप्नोति फलदं नित्यं दीपदः पुण्यभाङ् नरः यस्तु शुक्लत्रयोदश्यां पौषेऽत्र प्रयतो व्रती जागरं कुरुते धीरः स गच्छेद्भवनं हरेः जागरं विदधद्रात्रौ दीपं दत्त्वा तु सर्वशः होमं च कारयेद्विप्रो नियतात्मा शुचिव्रतः वैष्णवो विष्णुपूजां च कुर्यात् शृण्वन् हरेः कथां गीतवादित्रनृत्यैश्च विष्णुतोषणकारकैः कथाभिः पुण्ययुक्ताभिः जागृयात् शर्वरीं नरः ततः प्रभाते विमले स्नात्वा विधिवदादरात् विष्णुं सम्पूज्य विप्रांश्च देयं स्वर्णादिशक्तितः स्वर्णं चान्नं च वासांसि यो दद्यात् श्रद्धयान्वितः संगमे विधिवद् विद्वान् स याति परमां गतिम् वर्षे वर्षे तु कर्तव्यो जागरः पुण्यतत्परैः हरिः पूज्यो द्विजाः सम्यक् सन्तोष्याः शक्तितो नरैः तेन विष्णोः परा तुष्टिः पापानि विफलानि च भवन्ति निर्विषाः सर्पा यथा तार्क्ष्यस्य दर्शनात् तत्र स्नातो दिवं याति अत्र स्नातः सुखी भवेत् त्रिषु लोकेषु ये केचित् प्राणिनः सर्व एव ते तर्प्यमाणाः परां तृप्तिं यान्ति संगमजैर्जलैः भूतानामिह सर्वेषां दुःखोपहतचेतसां गतिमन्वेषमानानां न संगमसमागतिः सप्तवारान् सप्तपुरान् पुरुषश्चात्मना सह पुंसस्तारयते सर्वान् संगमे स्नानमाचरन् जात्यन्धैर्यः ते तुल्याः तथा पंगुभिरेव च समेत्यात्र च न स्नान्ति सरयु गर्घर संगमे वर्णानां ब्राह्मणो यद्वत् तथा तीर्थेषु संगमः सरयु गर्घरा योगे वैष्णवस्थो नरः सदा अत्र स्नानेन दानेन यथा शक्त्या जितेन्द्रियः होमेन विधियुक्तेन नरः स्वर्गमवाप्नुयात् नरो वा यदि वा नारी विधिवत् स्नानमाचरेत् स्वर्गलोकनिवासो हि भवेत् तस्य न संशयः यथा वह्निर्दहेत् सर्वं शुष्कम् आर्द्रमथापि वा भस्मीभवन्ति पापानि तत्समागममज्जनात् एकतः सर्वतीर्थानि नानाविधिफलानि वै सरयुगर्घरोत्पन्न संगमस्त्वधिको भवेत् सर्वतीर्थावगाहस्य फलं यादृक् स्मृतं श्रुतौ तादृक् फलं नृणां सम्यक् भवेत् संगममज्जनात् गोप्रताराभिदं तीर्थमपरं वर्तते नघ सन्निधौ संगमस्येव महापातकनाशनम् यत्र स्नानेन दानेन
न शोचति नरः क्वचित् गोप्रतार समं तीर्थं न भूतं न भविष्यति वाराणस्यां यथा विद्वन् वर्तते मणिकर्णिका उज्जयिन्यां यथा विप्र महाकालनिकेतनं नैमिषे चक्रवापी तु यथा तीर्थतमा स्मृता अयोध्यायां तथा विप्र गोप्रताराभिधं महत् यत्र रामाज्ञया विद्वन् साकेतनगरी जनाः अवापुः स्वर्गमतुलं निमज्य परमाम्बसी व्यास उवाच अवापुस्थे कथं स्वर्गं साकेतनगरी जनाः कथं च रघवो विद्वन् एतत् कथय सुव्रत अगस्त्य उवाच सावधान शृणु मुने कथाम् एतां सुविस्तरात् यथा जगाम रामोऽसौ स्वर्गं च सपुरीजनः पुरा रामो विधायैव देवकार्यमतं धृतः स्वर्गं गन्तुं मनश्चक्रे भ्रातृभ्यां सह वीरधीः ततो निशम्य चारेण वानराः कामरूपिणः वृक्षगोपुच्च रक्षांसि समुत्पेतुरनेकशः देवगन्धर्वपुत्राश्च ऋषिपुत्राश्च वानराः रामक्षयं विदित्वा तु सर्व एव समागताः ते राममनुगत्योचुः सर्वे वानरयूथपाः तवानुगमने राजन् सम्प्राप्ताः स्म इहानघ यदि राम विनास्माभिः गच्छेस्त्वं पुरुषर्षभ सर्वे खलु हताः स्याम दण्डेन महता नृप श्रुत्वा तु वचनं तेषां वृक्षवानरराक्षसां विभीषणमुवाचाथ राघवस्तक्षणं गिरा यावत् प्रजा धरिष्यन्ति तावदेव विभीषण कारयस्व महद्राज्यं लङ्कां त्वं पालयिष्यसि शाधिराज्यं च खल्वेतन् नान्यथा मे वचः कुरु प्रजास्त्वं रक्ष धर्मेण नोत्तरं वक्तुमर्हसि एवमुक्त्वा तु काकुत्स्थो हनुमन्तमथाब्रवीद् वायुपुत्र चिरञ्जीव मा प्रतिज्ञां रथा कृताः यावल्लोका वदिष्यन्ति मत्कथां वानरर्षभ तावत् त्वं धारय प्राणान् प्रतिज्ञां प्रतिपालयन् मैन्दश्च द्विदश्चैव अमृतप्राशनावुभौ यावल्लोका धरिष्यन्ति तावदेतौ धरिष्यतः पुत्रपौत्राश्च येऽस्माकं तान् रक्षन्त्विह वानराः एवमुक्त्वा तु काकुत्स्थः सर्वानथ च वानरान् मया सार्धं प्रयातेति तदा तान् राघवो ब्रवीत् प्रभातायां तु शर्वर्यां पृथुवक्षा महाभुजः रामः कमलपत्राक्षः पुरोधसम् अथाब्रवीत् अग्निहोत्राणि यान्त्वग्रे दीप्यमानानि सर्वशः वाजपेयातिरात्राणि निर्यान्तु च ममाग्रतः ततो वसिष्ठस्तेजस्वी सर्वं निश्चित्य चेतसा चकार विधिवत्कर्म महाप्रास्थानिकं विधिं ततः क्षौमाम्बरधरो ब्रह्मचर्य समन्वितः कुशानादाय पाणिभ्यां महाप्रस्थानमुद्यतः न व्याहरच्छुभं किञ्चिदशुभं वा नरेश्वरः निष्क्रम्य नगरात् तस्मात् सागरादिव चन्द्रमाः रामस्य सव्यपार्श्वे तु सपद्माश्री समाश्रिता दक्षिणे ह्रीर्विशालाक्षी व्यवसायस्तथाग्रतः नानाविधायुधान्यत्र धनुर्ज्या प्रभृतीनि च अनुव्रजन्ति काकुत्स्थं
सर्वे पुरुषविग्रहाः वेदो ब्राह्मणरूपेण सावित्री सव्यदक्षिणे ओंकारोऽथ वषट्कारः सर्वे रामं तदा व्रजन् ऋषयश्च महात्मानः सर्वे चैव महीधराः अनुगच्छन्ति काकुत्स्थं स्वर्गद्वारम् उपस्थितम् तथानुयान्ति काकुत्स्थम् अन्तःपुरगताः स्त्रियः सवृद्धबालदासीकाः सपर्षद्वाररक्षकाः सान्तःपुरश्च भरतः शत्रुघ्नसहितो ययौ रामं व्रजन्तमागम्य रघुवंशमनुव्रताः ततो विप्रा महात्मानः साग्निहोत्रा समन्ततः सपुत्रदाराः काकुत्स्थम् अनुगच्छन्ति सर्वशः मन्त्रिणो भृत्ययुक्ताश्च सपुत्राः सह बान्धवाः सर्वे ते सानुगाश्चैव ह्यनुयाताश्च राघवं न कश्चित् तत्र दीनो भून्न भीतो नातिदुःखितः प्रहृष्टा मुदिता सर्वे बभूवुः परमाद्भुताः द्रष्टुकामाश्च निर्वाणं राज्ञो जनपदास्तथा सम्प्राप्तास्तेऽपि दृष्ट्वैव नभो मार्गेण चक्रिणं ऋक्षवानररक्षांसि जनाश्च पुरवासिनः आगत्य परया भक्त्या पृष्ठतः समुपाययुः तानि भूतानि नगरे ह्यन्तर्धानगतान्यपि राघवं तेऽप्यनुययुः स्वर्गद्वारमुपस्थितं यानि पश्यन्ति काकुत्स्थं स्थावराणि चराणि च सत्त्वानि स्वर्गगमने मतिं कुर्वन्ति तान्यपि नासीत् सत्त्वमयोध्यायां सुसूक्ष्मामपि किञ्चन यद्राघवं नानुयाति स्वर्गद्वारमुपस्थितम् अथार्धयोजनं गत्वा नदीं पश्चान्मुखो ययौ सरयूं पुण्यसलिलां ददर्श रघुनन्दनः अथ तस्मिन् मुहूर्ते तु ब्रह्मालोकपितामहः सर्वैः परिवृतो देवैः ऋषिभिश्च महात्मभिः आययौ तत्र काकुत्स्थं स्वर्गद्वारमुपस्थितं विमानशतकोटिभिः दिव्याभिः सर्वतो वृतः दीपयन् सर्वतो व्योम ज्योतिर्भूतमनुत्तमं स्वयं प्रभैश्च तेजोभिः महद्भिः पुण्यकर्मभिः पुण्यावाता ववुस्तत्र गन्धवन्तः सुखप्रदाः सुपुण्यपुष्पवर्षं च वायुयुक्तं महाजवं गन्धर्वैरप्सरोभिश्च तस्मिन् सूर्य उपस्थितः सरयूसलिलं रामः पद्भ्यां समुपास्पृशत् ततो ब्रह्मासुरैर्युक्तः स्तोतुं समुपचक्रमे त्वं हि लोकपतिर्देवः न त्वां जानाति कश्चन अहं ते वै विशालाक्ष भूतपूर्वपरिग्रहः त्वमचिन्त्यं महद्भूतमक्षय्यं लोकसङ्ग्रहे यामिच्छसि महावीर्य तां तनुं प्रविशस्वकां पितामहस्य वचनात् इदमेवाविशत्स्वयं सुदिव्यं वैष्णवं तेजः संसारं सहानुजः ततो विष्णुतनुं देवा पूजयन्तः सुरोत्तमं साध्या मरुद्गणाश्चैव सेन्द्राः साग्निपुरोगमाः ये च दिव्या ऋषिगणाः गन्धर्वाप्सरसस्तथा सुपर्णो नागयक्षाश्च दैत्यदानवराक्षसाः देवाः प्रहृष्टा मुदिताः सर्वे पूर्णमनोरथाः साधु साध्विति ते सर्वे त्रिदिवस्था बभाषिरे अत विष्णुर्महातेजाः पितामहमुवाचः येषां लोकं
जनौघानां दातुमर्हसि सुव्रत इमे तु सर्वे मत्स्नेहात् आयाता सर्वमानवाः भक्ताश्च भक्तिमन्तश्च त्यक्तात्मानोऽपि सर्वशः तच्छ्रुत्वा विष्णुकथितं सर्वलोकेश्वरो ब्रवीत् लोकं संतानिकं नाम संस्थास्यन्ति हि मानवाः स्वर्गद्वारेऽत्र वै तीर्थे राममेवानुचिन्तयन् प्राणान् त्यजति भक्त्या वै स संतानं परं लभेत् सर्वे संतानिकं नाम ब्रह्मलोकादनन्तरम् वानराश्च स्वकां योनिं राक्षसाश्चापि राक्षसीम् यस्या विनिसृता ये वै सुरासुरतनूद्भवाः आदित्यतनयश्चैव सुग्रीवः सूर्यमण्डलं ऋषयो नागयक्षाश्च प्रयास्यन्ति स्वकारणं तथा ब्रुवति देवेशे गोप्रतारमुपस्थितं तज्जलं सरयूं भेजे परिपूर्णं ततो जलम् अवगाह्य जलं सर्वे प्राणांस्त्यक्त्वा प्रहृष्टवत् मानुषं देहमुत्सृज्य ते विमानान्यतारुहन् तिर्यज्ञो निगता ये च प्रविश्य सरयूं तदा देहत्यागं च ते तत्र कृत्वा दिव्यवपुर्धराः तथान्यानपि सत्त्वानि स्थावराणि चराणि च प्राप्य सोत्तमदेहं वै देवलोकमुपागमन् तस्मिंस्तत्र समापन्ने वानरार्क्षराक्षसाः तेऽपि प्रविविशुर् सर्वे देहान्निक्षिप्य वै तदा स्वर्गं गताः सर्वे स्मृत्वा लोकगुरुं विभुं जगाम त्रिदशैः सार्धं रामो हृष्टो महामतिः अतस्तद् गोप्रताराख्यं तीर्थं विख्यातिमागतं गोप्रतारे परो मोक्षः नान्यतीर्थेषु विद्यते जन्मान्तरशतैर्विप्र योगोऽयं यदि लभ्यते मुक्तिर्भवति तत्त्वेकजन्मना लभ्यते न वा गोप्रतारे न संदेहो हरिर्भक्त्या सुनिष्ठितः एकेन जन्मनान्योऽपि योगमोक्षं च विन्दति गोप्रतारे नरो विद्वान् योऽपि स्नाति सुनिश्चितः विशत्यसौ परं स्थानं योगिनामपि दुर्लभं कार्तिक्यां च विशेषेण स्नातव्यं विजितेन्द्रियैः कार्तिके मासि विप्रर्षे सर्वे देवाः सवासवाः स्नातुमायां च योध्यायां गोप्रतारे विशेषतः गोप्रतार समं तीर्थं न भूतं न भविष्यति यत्र प्रयागराजोऽपि स्नातुमायाति कार्तिके निष्पापः कलुषं त्यक्त्वा शुक्लाङ्गस्थितकञ्चुकः शुद्ध्यर्थं साधुकामोऽसौ प्रयागे मुनिसत्तमः यानि कानि च तीर्थानि भूमौ दिव्यानि सुव्रत कार्तिक्यां तानि सर्वाणि गोप्रतारं वसन्ति वै गोप्रतारे जपो होमः स्नानं दानं च शक्तितः सर्वमक्षयतां याति श्रद्धया नियमव्रतम् कार्तिके प्राप्य तद्यान्ति तीर्थानि सकलान्यपि गोप्रतारं गमिष्यामः पापं त्यक्तुमितीच्छया गोप्रतारे कृतं स्नानं सर्वपापप्रणाशनं गोप्रतारे नरस्नात्वा दृष्ट्वा गुप्तहरिं विभुं सर्वपापैः प्रमुच्येत नात्र कार्या विचारणा विष्णुमुद्दिश्य विप्राणां पूजनं च विशेषतः कर्तव्यं श्रद्धया युक्तैः स्नानपूर्वं यतव्रतैः पयस्विनी च गौर्देया सालङ्कारा च शक्तितः
विप्राय वेदविदुषे नियमव्रतशालिने ब्राह्मणायाति शुचये विष्णुप्रीत्यै यतात्मना अन्नं बहुविधं हेम वासांसि विविधानि च दातव्यानि हरेः प्राप्त्यै भक्त्या परमया युतैः सूर्यग्रहे कुरुक्षेत्रे नर्मदायां शशिग्रहे तुलादानस्य यत्पुण्यं तदत्र दीपदानतः घृतेन दीपको यस्य तिलतैलेन वा पुनः ज्वलते मुनिशार्दूल हयमेधेन तस्य किम् तेनेष्टं क्रतुभिः सर्वैः कृतं तीर्थावगाहनं दीपदानं कृतं येन कार्तिके केशवाग्रतः नानाविधानि तीर्थानि भुक्तिमुक्तिप्रदानि च गोप्रतारस्य तान्यत्र कलां नार्हन्ति षोडशीं स्वर्णम् अल्पं च यो दद्यात् ब्राह्मणे वेदपारगे शुभां गतिमवाप्नोति ह्यग्निवच्चैव दीप्यते गोप्रताराभिधे तीर्थे त्रिलोकी विश्रुते द्विज दत्वान्नं च विधानेन न स भूयो भिजायते तत्र स्नानं तु यः कुर्यात् विप्रान् सन्तर्पयेन्नरः सौत्रामणेश्च यज्ञस्य फलं प्राप्नोति मानवः यथाहारस्तु यस्तिष्ठेन्मासं तत्र यतव्रतः यावज्जीव कृतं पापं सहसा तस्य नश्यति अग्निप्रवेशं ये कुर्यात् गोप्रतारे विधानतः ते विशन्ति पदं विष्णोः निस्सन्दग्धं तपोदन कुर्वन्त्यनशनं येऽत्र विष्णुभक्त्या सुनिश्चिताः न तेषां पुनरावृत्तिः कल्पकोटिशतैरपि अर्चयेद्यस्तु गोविन्दं गोप्रतारे हि मानवः दशसौवर्णिकं पुण्यं गोप्रतारे प्रकट्यते अग्निहोत्रफलो धूपो गोविन्दस्य समर्पितः भूमिदानेन सदृशं गन्धदानफलं स्मृतम् अत्यद्भुतमिदं विद्वन् स्थानमेतत् प्रकीर्तितं कार्तिक्यां तु विशेषेण अत्र स्नात्वा शुचिव्रतः स्वर्गद्वारे नरस्नात्वा दशस्वर्णफलं लभेत् स्वर्णदः स्वर्गवासी च यो दद्यात् श्रद्धयान्वितः सुतीर्थे पर्वणि श्रेष्ठे दशस्वर्णफलप्रदे ज्येष्ठशुक्लचतुर्दश्यां रात्रौ जागरणं चरेत् उपोषितः शुचिः स्नातो विष्णुपूजनतत्परः दीपं दद्यात् प्रयत्नेन नानाफलविदायिनम् तावद्व्रजति पुण्यानि स्वर्गे मर्त्ये रसातले यावद्दद्यात् जले दीपं कार्तिके केशवाग्रतः पौर्णमास्यां प्रभाते तु स्नात्वा निर्मलमानसः हरिं सम्पूज्य विधिवद्विधाय श्राद्धमादरात् दत्त्वान्नं च यथाशक्त्या संतोष्य ब्राह्मणांस्ततः वस्त्रादिभिरलङ्कारैः सम्पूज्य द्विजदम्पती विभुं गुप्तहरिं दृष्ट्वा सम्पूज्य तु विशेषतः नमस्कृत्यानुतत्तीर्थं शुचिस्तद्गतमानसः स्वर्गद्वारे च विधिवत् मध्याह्ने स्नानमाचरेत् सर्वपापविशुद्धात्मा विष्णुलोके महीयते इति परमविधानैर्गोप्रतारे विधाय प्रतितसुकृतमूर्तिः स्नानमुच्चैः प्रयत्नात् कलितनिखिलपापः पूजयित्वादरेण अच्युतम् अमलविकाशो विष्णुसायुज्यमेति इति श्रीस्कान्दे महापुराणे एकाशीतिसाहस्र्यां संहितायां द्वितीये वैष्णवखण्डे अयोध्यामाहात्म्ये स्वर्गद्वार गोप्रतारतीर्थमाहात्म्यवर्णनं नाम षष्ठोऽध्यायः।